निर्वाणसर्गं निर्वाणशतकम् आदि शंकराचार्य विरचितं षट्श्लोक संग्रहम् अस्ति। आत्मषट्कम् इति च ज्ञायते। अहं गोस्मि इति प्रश्न उत्पद्यते। तदा आत्मानं तस्य स्वाभाविकस्थिति प्रति मार्गदर्शनं कर्तुं प्रयतते। निर्वाण शतकस्य प्रमुखविशेषताः लोकतेलक आदि शंकरः सासी षट् श्लोकः अन्य नाम आत्म सद्गम विषय आत्मानः स्वभावस्य साक्षात्कारः प्रयोजनम् आत्म साक्षात्कारं साक्षात्कृत्य आत्माया यथार्थस्वभावस्य आविष्कारः सारः अहं न मनः बुद्धि अहंकारः अहं न इन्द्रियाणि अहं न पंच तत्त्वानि अहम् आनन्ददायक शिवः अन्वयः प्रत्येकस्य गीतस्य अन्ये चिदानन्दरूपा शिवोऽहम् इति षट् शक्ति समाविष्टा अस्ति यस्य अर्थ अस्ति अहं शिवस्य आनन्दमयस्वरूपम् इति संक्षेपेण निर्वाणषट्कम् आत्मानः ज्ञानम् आत्माया यथार्थस्वभावस्य साक्षात्कारं शिवत्वं च मार्गदर्शनं करोति। निर्वाणषट्कम् ओम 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 शिवोऽहं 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 मनोबुद्ध्यहंकार चिन्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योम मूर्धभूमिर्न तेजो न वायुः चिदानन्दरूपः शिवोऽहं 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 न च प्राणसंज्ञो न वैभञ्च वायुः न वा शब्दधातुर्न वा पञ्चकोशाः न वा क्वाणि पादौ न चोभस्तपापुपायु चिदानन्दरूपः शिवोऽहं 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 न मे द्वेषरागौ न मे लोभमोहौ मदौ नैव मे नैव मात्सर्यभावः न धर्मः न चार्दो न कामो न मोक्षः चिदानन्दरूप शिवोऽहं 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 न पुण्य न पापं न सौख्यं न दुःखं न मद्रो मन्त्रो न तीर्थं न देवेधा न यज्ञः अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपः शिवोऽहं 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 न मृत्युर्न संगा न मे जाभिभेदः पिता नैव मे नैव माता न जन्मः न बन्धुर्न मित्रं गुरुर्नैव शिष्य चिदानन्दरूपः शिवोऽहं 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 शिवोऽहम् अहं निर्विकल्पो निराकाररूपो विभूत्वाच्च सर्वत्र सर्वेन्द्रियाणां न चासङ्गतं नैव बुद्धिर्नैपेयः मेयः न वा बन्धनं नैव मुक्तिर्न बन्तः चिदानन्दरूप शिवोऽहं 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 शिवोऽहम्